पंचामृत गणपति जी पर सूर्य को छोड़े जाएंगे। ठीक। ओम भद्रं कर्णेभिः गणयाम देवा भद्रं वक्षेमाक्षभजत्राः स्थिरैरङ्गैः सुष्ठुवागुंसस्तनो गर्वक्षेमहि देवहितं जदायुः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं भरतासि त्वमेव केवलं भरतासि त्वमेव सर्वं खलमिदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अव त्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात् अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमय विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यते सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्तात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधाराशिवासि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ते नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों गणादीन् पूर्वमोच्चार्य वर्णादीस्तदनन्तरम् अनुस्वारः परतरः परदेन्दुलसितं त्वरेण रुध्वम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपं ककारो मध्यमरूपम् अनुस्वारश्चान्तरूपं विन्दरुत्तररूपं नादः सन्धानं शगुंहितासन्धे शैषा गणेश विद्या गणकऋषिः निश्चितगायत्री छन्दः गणपतिर्देवता। ओम गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं बिभ्राणमूषकध्वजं रक्तमलम्बोदरं दूर्वाकर्णकं रक्तवाफसं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति या नित्यं भयोगे योगिनां वरः। नमो प्रातपदये नमो गणपतये नमः प्रमथपदये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। ओम द्यौः शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्शिवे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ओम शान्तिः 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 सुशान्तिर्भक्तिर्महाराधिपतये नमः। श्री गणेश भगवान की जय।